श्रीमातृका पंचकम् आस्तां तावदीयं प्रसूति समये दुर्वारशूलव्यथा नैरुज्यं तनुशोषणं मलमयी शय्या च संवत्सरी एकस्यापि न गर्भभारभरणक्लेशस्य यस्याक्षमो दातुं निष्कृतिम् उन्नतोऽपि तनयः तस्यै जनन्यै नमः। गुरुकुलमुपसृत्य स्वप्नकाले तु दृष्ट्वा यति समुचितवेषं प्रारुदो मां त्वमुच्चैः गुरुकुलमथ सर्वं प्रारुदत्ते समक्षं सपदि चरणयोस्ते मातरस्तु प्रणामः। न दत्तं मातत्ते मरणसमये तोयमपि वा स्वधावानो देया मरणदिवसे श्राद्धविधिना न जप्तो मातत्ते मरणसमये तारकमनुः अकाले सम्प्राप्ते मयि कुरु दयां मातरतुलाम्। मुक्तामणिस्त्वं नयनं ममेति राजेति जीवेति चिरं सुतत्वम् इत्युक्तवत्यास्तव वाचि मातः ददाम्यहं तण्डुलमेष शुष्कम्। अम्ब इति तात इति शिव इति तस्मिन् प्रसूतिकाले यदवोच उच्चैः कृष्ण इति गोविन्द हरे मुकुन्द इत्यहो जनन्यै रचितोऽयं मञ्जलिः।